श्री लोगस्स सूत्र। लोगस्स उज्जो अगरे धम्म तित्थ यरे जिणे अरिहन्ते कित्त इस्सं च उवि सम्पि केवली उसभमजि अं च वन्दे सम्भवमभिनन्दनं च सुम इं च पउमप्पहं सुपासं जिनं च चन्दप्पहं वन्दे सुविहिं च पुप्फदन्तं सिअलसिज्जंस वासुपूज्यं च विमलमणन्तं च जिनं धम्मं सन्तिं च वन्दामि कुन्थुम् अरं च मल्लिं वन्दे मुनिसुव्वयं नमिजिनं च वन्दामि रिट्ठनेमिं पासं तः बद्धमानं च एवं ए अभिथु आ विहूय रयमलापहीन जरमरणा च उवि सम्पि जिनवरा तित्थय रामे पश्यन्तु कित्तीय वन्दीय महिया जे ए लोगस्स उत्तमा सिद्धा आरुग्य बोहिलाभं समाहि वरमुत्तमं दिन्तु चन्देषु निम्मलयरा आइच्चेषु अहियं पयासयरा सागरवरगम्भीरा सिद्धा सिद्धिं मम दिशन्तु।